वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ क्व सूर्यप्रभवो वंशः क्व चाल्प विषयामती तितिर्षोर्धस्तरन्मोहात् दोडोऽपि नास्मि सागरं मन्दकवीयस प्रार्थी गमिष्याम्योपहास्यतं प्रांशुलभ्ये फले लोभा दुर्बाहोरिव वामनः अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिरे वज्रे समुत्कीर्णे सूत्रस्यैवास्ति मे गतिः मनोवज्रे समुत्कीर्णे सूत्रस्यैवास्ति मे गतिः यत्प्रोपाळे सतः सर्वे केन्द्रे साध्याति बहुकसः इष्टं दातुं समर्थास्यो संग्रामं शिरसानुमा सूर्योदयात् यातकालं सावनेष्टं प्रकीर्तितं पञ्चाङ्गस्तं विश्रमाणं पङ्क्तिसंज्ञं बुधे स्मृतम् अनयोरन्तरं कार्यम् अवशिष्टं दिनादिकं पङ्क्तयाधिक्य यातसंज्ञम् ऐष्यामिष्टाधिके भवेत् याते सकाले न दिनादिकेन निगिनी गतिखाङ्गनिताप्तमागा चोध्याश्चयोज्य स्फुटखेचरेषु पाते तथाव क्रखगे प्रतीपम्।